श्रीगणेशाय नमः। अथ श्रीनारायणकवचम्। ॐ हरिर्विदध्यां मम सर्वरक्षां न्यस्तां विपद्महापतगेन्द्रपृष्ठे दरारिचर्मासि गदेषु चाप पाशान् दधानोऽष्टगुणोऽष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवामनो त्रिविक्रमः केवतु विश्वरूपः दुर्गेष्वटव्याधिमुखादिषु प्रभुः पायान् नृसिंहो सुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतंश्च रक्षत्वसोमाध्वनियज्ञकल्पः स्वदंश्रयोन्नीतधरोवराः रामोद्रिकूटेष्वथ विप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामोग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरस्य हासात् दत्तस्त्वयोगाद्रथ योगनाथः पायात् गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवात् धयशीर्षा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयाद्रीषभो निर्जितात्मा यज्ञश्च लोकादवताज्जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बोद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कलैः कालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरव्यात् गोविन्द आसङ्गवमात्तवेणुः नारायणः प्राण उदात्तशक्तिर्मध्यं दिने विष्णुररीन्द्रपाणिः देवोपराह्णे मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे ऋषिकेश उतार्द्ररात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवासधामा पररात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यप्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तान्नलतिग्मनेमि भ्रमसमन्तात् भगवत्प्रयुक्तम् दन्दग्धिदन्दग्ध्यरिसैन्यमाशु कक्षं यथा वातसखो हुताशः गदेशनिस्पर्शनविस्फुलिङ्गे निष्पिण्डिनिष्पिण्ड्यजितप्रयासी कुसुमाण्डवैनायकयक्षरक्षो भूतग्रहचूर्णयचूर्णयारिन् त्वं यातु दानप्रमथप्रेतमात्री पिशाच विप्रग्रहघोरदृष्टिं दरेन्द्रविद्रावय कृष्णपूरितो
भीमस्वनोरेर्हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिसैन्य मीशप्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चर्मञ्छतचन्द्रचादयद् विषामघोनां हरपापचक्षुषां यन्नो भयं गृहेभ्यो भूत् केतुभ्यो नृप एव च सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्यो होभ्य एव वा सर्वाण्येतानि भगवन् नामरूपास्त्रकीर्तनात् प्रयान्तो संशयं सद्यो येन श्रेयः प्रतीपताः गरुडो भगवान् स्तोत्रस्तो भक्षन्दो मयः प्रभुः रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्सेनः स्वनाभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयात् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकाम्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वे स्वरूपैर्नः सदा सर्वत्र सर्वगः विदीक्षु दीक्षुर्भवतः समन्ता दन्तर्बहिर्भगवान् नरसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसाग्रस्तसमास्ततेजाः मघवन्निदमाख्यातं वर्मनारायणात्मकं विजेष्यस्यञ्जसा येन दंशितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदावासं स्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चिद्भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हि चेत् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहोसमरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा